गंध पुष्प धूप दीप। घंटी अपनो में नहि छै, घंटी अपना घंटी नहि छै। सूर्यादि पंचदेवता भ्यो नमः। घंटी नहि छै। जल लियौ। इदमाचमनीयं सूर्यादि पंचदेवता भ्यो नमः। एकटा चाभी हमरो लगमे है। फूल लियौ। पप्पू। एक पुष्पांजलि सूर्यादि पंचदेवता भ्यो नमः। तिल लियौ। ओम भूर्भुवः स्वः भगवन श्री विष्णु इहागच्छ इह तिष्ठ। दोसर ठाम राखू। जल लऽ लिअ। एतानि पाद्य अर्घ आचमनी स्नानीय पुनराचमन्यानि भगवते श्री विष्णवे नमः। चंदन लऽ लिअ। इदमनुलेपनं भगवते श्री विष्णवे नमः। ज्योति एते जपतिला भगवते श्री विष्णवे नमः। हाँ, देखियौ, आब सुन्दर भगवान। एतानि पुष्पाणि भगवते श्री विष्णवे नमः। तुलसी पत्र। एतानि तुलसी पत्राणि भगवते श्री विष्णवे नमः। डूबि लियौ। इदं एतानि दुर्वादलानि भगवते श्री विष्णवे नमः। बेलपत्र। इदं बेलपत्रं भगवते श्री विष्णवे नमः। जल लियौ। एतानि गन्धपुष्प धूपदीप ताम्बूल यथाभाग नानाविध नैवेद्यानि भगवते श्री विष्णवे नमः। फिर लियो जल। इदमाचमनीयं भगवते श्री विष्णवे नमः। फूल लियो। ओम शांताकारं भुजगशयनं पद्मनाभं सूर्य।